Namaste devotees. This is a very rare day and you are very lucky if you get this wonderful and rare mantra today. It is Panchami today. The speciality of this Panchami is that this Panchami has come on Tuesday and along with this Ashlesha Nakshatra has come today. Both Ashlesha Nakshatra and Tuesday are Nagadeva's favorite. So, I have chanted a very powerful Nagakavacha mantra today. By listening to this powerful mantra with devotion for 108 times each in the morning and evening, protection will be obtained, Nagadoshas will be removed, and mental peace will also be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all options. Also comment as Om Shri Nagadevaya Namaha. ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवता नागराजस्तु फणामणि विराजितः ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः
देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणिर्विराजितः
ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः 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 ताराबीजं शिवा शक्तिः क्रोधबीजस्तु कीलकः
देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः
ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः
देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलकः देवतानागराजस्तु फणामणि विराजितः।